ले गायत्री माता की আর বড় বসুন না ॐ भूर्भुवः स्वः तस्य विदुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा इदं गायते इदं नामः ॐ भूर्भुवः स्वः तस्य विदुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा इदं गायते इदं नामः ॐ भूर्भुवः स्वः तस्य विदुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा इदं गायते इदं नामः ॐ त्र्यम्बकं यजामहे शुभं किं पुष्टिवर्धनम् उर्वारुकमिव वन्दनात् मृत्योर्मुक्षीयमारुतात् स्वाहा इदं महामृत्युञ्जय इदं नामः ॐ सरस्वती विद्महे ब्रह्मपुत्रे धीमहि तन्नो देवी प्रचोदयात् स्वाहा इदं सरस्वती गायत्रीदं नामः ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तनुमारुति प्रचोदयात् स्वाहा इदं हनुमान् गायत्रीदं नामः ॐ चक्रप्रज्ञाय विद्महे महाकालाय धीमहि तनुश्याम प्रचोदयात् स्वाहा इदं महाकालाय इदं नामः ॐ सकलसुधाय विद्महे महाशक्ते धीमहि तनु भगवती प्रचोदयात् स्वाहा इदं महाशक्ते इदं नामः समस्त प्रणाम करी Thank you.